लोककर्ता पशुपति महाकर्ता अधोक्षज अक्षर परम ब्रह्म बलवान शुक्र नित्य अनीश शुद्धात्मा शुद्ध मान गति हवि प्रसाद बल दर्प तर्पण हव्य इंद्रजीत वेदकार सूत्रकार विद्वान परमर्दन महामेघ निवासी महागौर वंशी कर अग्निज्वाल महाज्वाल परिद्रुमावृत रवि दीक्षण शंकर अनित्य पंचसवि द्रुमलोचन नील अंगतुप्लुत शोभन नर विग्रह स्वस्ति स्वस्थ स्वभाव भोगी भोगकर लघु उत्संग महांग महागर्भ प्रतापवान कृष्णवर्ण सुवर्ण इंद्रिय सर्वर्णिक महापाद महाहस्त महाकाय महाजश महामृदा महामात्र महामित्र नगलाय महास्कंद महाकर्ण महोष्ठ महान हनु महानास महाकंठ महाग्रीव शमशानवान महाबल महातेज अंतरात्मा मृगलया लंबितोष्ठ निष्ठ महामाया पयोनिधि महादंत महादृष्ट महाजिहा महामुख महानख महाराम महारोम महाकेश महायट अस्पतन प्रसाद प्रत्यय गीत साधक प्रस्वेदन अस्वेद बेहन आदिक महामुनि वृषक वृषकेतु अनल वायुवाहन मंडली मेरुवास देववाहन अर्थ अदर्व शीर्ष समास्या ऋक सहस्त्र जितेक्षण या यजुजा पादभुज गुहा प्रकाशोज अमोदार्थ प्रसाद अंतर्वार्या सुदर्शन उपहार प्रिय सर्वक कनक कांचन स्थित नाभि नंदिकर हार हमारे पुष्कर रथपति सतपति स्थित सर्वशास्त्र धन आज्ञ यज्ञ यजवा समाहित नग नील कवि काल मकर कालपूजित सगन गणकार भूतबावन सरिथा वसमशाही बसम गोप्ता बसम पूत भूततनु गण आगम विलोप महात्मा सर्वपूजित शुक्ल स्त्री रूप संपन्न शुचि भूत निशेषवित आश्रमस्थ कपोतस्थ विश्वकर्मा पति विराट विश्लाक आक्षाखा त्रामशोष्ठ अंबुजाल सुनिश्चित कपिल कलश स्थूल आयुध रमोश गंधर्व अदिति त्राक्ष अविवेक सुशारथ परशव दायुध देव अर्धकारी सुवांदव तुम्बवीन महाकोप उदरवरेता जलशे उग्र वंशकर वंश वंशवादी अनितिथि सर्वांगरूपी मायावी सुहद अनिल बल बंधन बंधकर्ता सुबंधन विमोचन राक्षंज्ञन कामरी महादृष्ट महायुद्ध लिंबित लिंबोधष्ट लंबहस्त बरबरद बाहु अनिति सर्व शंकर ओकोपन अमरेश महागौर विश्वदेव सुरारिहा अहिवृद्धनय चिकेतान इली अजेकपातु निरीक्षिति कपाली शम कुमार महागिरी धन्वंतरी द्युमकेतु सूर्य वैश्रवण दाता विष्णु शंकर मित्र त्वष्टा तर ध्रुव प्रवास पर्वत वायु अयर्मा सविता रवि दुति विदाता मंददाता भूतवावन नीर तीर्थ भीम सर्वकर्मा गुणदुहा पगगर्भ महागर्भ चंद्रवक्त्र नव अनग बलवान उपशांत पुराण पुण्यकृत तम क्रूरकर्ता क्रूरवासी तनु आत्मा महोषध सवा सर्वाश्य सर्वचारी प्राणेश प्राणीनापति देवदेव सुखोत्सित सत असत सर्वरत्नवित कैलास्थ गुहावासी हिमवद गिरीश सृश्य कुलहारी कुलाकर्ता बहुचित बहुप्रज प्राणेश बंदकी वृक्ष नुकुल अद्रिक हसग्रीव महाजानु अलोल महाशुद्धि सिंधकारी सिद्धरात छंद व्याकरणो दवव सिंहनाद सिंहदृष्ट सिंहास्य सिंहवाहन परमात्मा जगतकाल काल कंपी तरु तनु सारंग भूतचाक्र केतुमाली सुवेदक भूताल्य भूतपति होरोत्र मल अमल वसुभृत सर्वभूतात्मा निश्चल सुबुद्धि बुद्ध। सर्वभूत नाम सहित निश्चल चल विद बुद्ध अमोद संयम हर्ष भोजन प्राणदारण धृतिमान मतिमान त्रक्ष सुकृत जुदापति गोपाल गोपति ग्राम गोचरण वसन हर हिरण्यबाहु गुहावास प्रवेश महामना महाकाम चित्तकाम जितेंद्र गंधार सुराप तापक कर्मरत हित महाभूत भूतभृत अप्सर गणसेवित महाकेतु धरादाता नेक तानरत स्वर अविदेनीय अवेग सर्वज्ञ सुखावह तारण चरण दाता परिदा परिपूजित संजोगी वरदन वृद्ध गणिक गणादीप नित्य दाता सहाय देव सुरपति पति जुक्त जुक्त बाहु सुदेव सुवर्ण सुपवर्ण आहार सुषाढ़ स्कंदम हरित हर वयु बपु आवर्तमान अन्य वपुश्रेष्ठ महाबिपु शिखर विमर्शन सर्वलक्ष्य लक्षण भूषित अक्ष रथगीत सर्वभोगी महाबल सामान्य महामान्य तीर्थदेव महायज्ञ निर्जीव जीवन मंत्र सुवज्ञ बहु कर्कश रत्नभूत रत्नांग महान वनी पातवित मूल विशाल अमृत व्यापकता व्यक्त तपोनिधि आरोहण अधिरोह शीलधारी महातप महाकंठ महायोगी युग युगकर हरि जुगरूप महारूप बहन गहन नग न्याय निर्वापन अपाद पंडित अचलोपम बहुमाल महामाल शिपविष्ट सुलोचन विस्तार लवन कूप कुसाम कुसुमाग फलोदय श्रभ वृषभ पंग मणिबिंब जटाधर इंदु विसर्ग सुमख शूर सर्वायुध सह निवेदन सुधाजात सर्वद्वार महाधनु गिरावास विसर्ग सर्वलक्षण लक्षवित गंधमाली भगवान अनंत सर्वलक्षण संतान बहुबल बाहु सकल सर्वपावन करस्थाली कपाली ऊर्धसहनन युवा जनतंत्र विसुविख्यात लोक सर्वाश्रय मृदु मुंड विरूप विकृत दंडी कुंडी विक्रोवर्ण वर्षाक्ष कुकुंभ वज्री दीप्त तेज सहस्त्रपात सहस्त्रमूर्धा देवेंद्र सर्वदेवमय गुरु सहस्त्रबाहु सर्वांग शरण्य सर्वलोककृत पवित्र त्रिमधु मंत्र कनिष्ठ कृष्ण पिंगल ब्रह्म दंड बिनर माता शतंगन शतपाश धृत कला काष्ठा लव मात्रा मुहूर्त अहा क्षपा क्षण विश्व क्षेत्र प्रद बीज लिंग आग निर्मुख सदसद व्यक्त अव्यक्त पिता माता पितामह स्वर्ग द्वार मोक्ष द्वार प्रजा द्वार त्रिविष्टपम निर्वाण हृदय ब्रह्मलोक परागति देवासुर विरणे माता देवसुर प्रायण देवसुर गुरु देव देवसुर नमस्कृत देवासुर महामंत्र देवासुर गणाक्ष देवासुर गणमादाक्ष देवासुर गणाग्राणी देवादिदेव देवर्षि देवासुर वर प्रद देवासुरेश्वर विष्णु देवासुर महेश्वर सर्व देवमय अचिंत्य देवतात्मा सभ्य वयम उद्गत त्रिक्रम वैद वरद अवरज अंबर इज्या हस्ती व्याघ्री देवासिंह देवासिंह महाश्रव महाश्रव विभु विभुद्रा ग्रवाच सुर श्रेष्ठ सर्वदेव उत्तम संयुक्त शोभन वक्ता अशान प्रभव अवभव गुरु कांत निज सर्ग पवित्र सर्ववाहन श्रृंगी श्रृंगप्रिया बुद्र बबूर राजराज निरामय अभिराम सुशरण निराम सर्वसाधन ललाटाक्ष विश्वदेव हरणी ब्रह्म चर्स सथावराणाम पति नियत तेंद्र वर्तन सिद्धार्थ सर्वभूतार्थ अचित्य सत्य शुचिवर्त वर्तादीप परब्रह्म मुक्तानाम परमा गति विमुक्तु मुक्तकेश श्रीमान श्रीवर्धन जगत। इन नामों की प्रधानता के अनुसार मैंने भक्ति पूर्व समाहित चित्त होकर भगवान जगपति विभु शिव की स्तुति की। इस प्रकार उनकी आज्ञा पाकर मैंने भक्तों की गति स्वरूप शिव की स्तुति की। उन तंडी से शिव जी का स्तोत्र प्राप्त करके तीनों लोकों में विख्यात। तथा महायशस्वी राजा ने 1000 अश्वमेघ यज्ञ का फल प्राप्त कर प्रभु टंडे के तेजस से गणाधिप पद प्राप्त किया। हे द्विजो, जो इसे पढ़ता है, सुनता है अथवा ब्राह्मणों को सुनाता है, वे 1000 अश्वमेघ यज्ञ का फल अवश्य प्राप्त करता है। ब्राह्मणों का वध करने वाला, सुरापन करने वाला, सुवर्ण चुराने वाला, गुरु पत्नी के साथ भी विचार करने वाला, शरण में आए हुए वध का करने वाला, मित्र के साथ विश्वघात करने वाला, माता पिता का वध करने वाला, वीर हत्या करने वाला, भ्रूण हत्या करने वाला, शिव मंदिर वर्य प्रतन तीनों संध्या कालों में कर्म से जप करके उन्हें तीनों संध्याओं कालों में देव को पूजन करके समस्त पापों से मुक्त हो जाता है। इस प्रकार शिवलिंग महापुराण के अंतर्गत पूर्व भाग में रुद्र सहस्त्र नाम कथन नामक 65वां अध्याय पूर्ण हुआ।